चतुर्थोऽध्यायः इंद्रादि देवताओं द्वारा देवी की स्तुति। ध्यानम् ओम कालाभ्राभां कटाक्षैरी कुलभेदां मिले मौले वन्दे दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैर्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद दुर्गां ज्याख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामहे। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मानि सुरारिबले च दिव्या तां दुष्ट्वुः प्रणतीनाम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोदगमचारुदेहाः दिव्यादया ततमिदं जगदात्मशक्त्या निःशेष देवगणशक्तिसमूहमूर्त्या ताम्बिकां खिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विद्धातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च नहि वक्तुमलं वलं च सा चण्डिका खिलजगतात्परिपालनाय नाशाय चाशुभ्यभयस्य मतिं करोतु। या श्री स्वयं सुकृतीनां भवेन स्वलक्ष्मीः पापात्मनां कृतध्यां हृदयेषु बुद्धिः श्रद्धा सन्ता कुलजन प्रभोस्य लज्जा तां त्वां नताः स्म परिपालाय देवी विश्वं किं वर्णयाम तौ रूपमचिन्तयेत्मेतत् किं चातिर्वीर्यमसुरक्षयकारी भुरि किं चाहवेषु चारितानि त्वाद्भूतानि सर्वेषु दिव्यसुरदेव गणादिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषैर्नर्गायसे हरिहराधिविरीप्यपारा सर्वास्याखिलामिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिसत्त्वमाद्या यस्याः समस्तसूरता समुदिरेण तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यैषे त्वमेवं जनैः स्वधा च या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वमभ्यस्यसे शून्यतेन्द्रियत्वसारैः मोक्षार्थिर्भिर्मुनिर्भिरस्त समस्त दोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलगर्यजसां निधान मुद्गेथरम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिर्हन्त्री मेधासी देवी विदिताखिला शास्त्रसारा दुर्गासी दुर्गभव सागरनौरसंगां श्रीः कैटभारी हृदये ककृताधिवासा गौरी त्वमेव शशिमौलीकृतप्रतिष्ठा ईशितसहास्ममूलमलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तम कान्तिकान्तम् अत्यभूतं प्रहतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटिकरालमुद्दच्छाङ्क सदृशच्छवियन् सद्यः प्राणान्मुमोच महिषस्तत्त्वदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाश्यसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं
सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सिदति धर्मवर्गः धन्यास्त एव निभृतात्मजा भृत्युदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्मयानी देवी सकलानि सदैव कर्माण्य तदात्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च यत्ततो भवति प्रसादाल्लोचकत्रये अपि फलदा ननु देवी तेन दुर्गे स्मृता हरसि भीतिं शेषजन्तोः स्वस्थे स्मृता मतिं शुभां ददासि दारिद्र्यदुःखभयहारिणी का त्वदन्या सर्वोपकार करणाय सदाद्रचिता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युर्मधिगम्य दिवं प्रयान्तो मत्वेति नूनमहितान् विनिहंसि देवी दुष्टवैवं किं न भवति प्रकरोति भस्म सर्वासुरनरीषु यत्प्रहीणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकार विस्फुरणैस्तथोग्रे सुलाग्र कान्ते निविहेन दृशो सुराणां जनागदा यन्नागदा विलयं मनसो मन्दे मदिदुन्द खण्ड योग्याननं तव विलोक्यतां तदतेत दुर्वृत्तवृत्तशमनं तव देवी शीलं रूपं तथैव दविचिन्त्य मतुल्मन्यैः वीर्यं च हन्त्रे हृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव तया त्वथित्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यार्तिहारी कुत्र चिते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवी वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं नृपुनाशनेन त्रातं त्वया समरमूर्धनि ते अपि हत्वा नितादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नेव देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानि स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षारमस्मात् तथां स्थितां भुवं खड्गशूलगदादिनी यानि चास्त्राणि ते अम्बिके करपल्लवसङ्गिनी तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैर्स्त्रीर्दर्शैर्दिव्यैः धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच व्रियतां त्रिदशाः सर्वे यत्स्मतो विवाञ्छितमः देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिद्वा शिष्यते यद्व्यं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देव्य सत्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मर्त्यः सत्वैरेविस्त्वाः सतोष्यत्यमलानने तस्य विभर्वैधर्नदरादिसम्पदां वृद्धये स्म
प्रसन्ना त्वं भवेताः सर्वदाम्बिके। ऋषिर्वाच इति प्रसादिता देवीर्जगतोऽर्थे तथात्मनः तथेत्युभक्त्वा भद्रकाली बभूवान्तार्निहता नृप इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणीं पुनश्च गौरी देहात् सा समुद्भूता यथा भवत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृण्वस्व मया ख्यातं यथावत् कथयामि ते। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुक्रादिस्तु तिर्नाम चतुर्थोऽध्यायः।